अथ दुर्गाशतनामस्तोत्रम्। दुर्गाया शतनामानि शृणुतं भवगेहिनी। दुर्गा भवानी देवेशी विश्वनाथ प्रिया शिवा घोरद्रष्टाङ्करालास्या मुण्डमाला विभूषणा रुद्राणी तारिणी तारा माहेशी वल्लभा नारायणी जगद्धात्री महादेव प्रिया जया विजया च जयाराध्या सर्वाणी हरवल्लभा असिता चानिमा देवी लघिमा गरिमा तथा महेशक्ति विश्वेशी गौरी पर्वतनन्दिनी नित्या च निष्कलङ्का च निरीहा नित्यनूतना रक्ता रक्तमुखी वाणी वसुयुक्ता वसुप्रदा रामप्रिया रामरता रघुनाथ वरप्रदा राजेश्वरी राजरता कृष्णा कृष्णा वरप्रदा यशोदा राधिका चण्डी द्रौपदी रुक्मिणी तथा गुप्रिया गुरता भुवनविलासिनी गणेशजननी माता विश्वरूपा च जाह्नवी गंगा काली च काशी च भैरवी भुवनेश्वरी निर्मला च सुगंधा च देवकी देवपूजिता दक्षजा दक्षिणा दक्षा दक्षयज्ञविनाशिनी सुशीला सुंदरी सौम्या मातंगी कमला कला निशुंभनाशिनी शुंभनाशिनी चंडनाशिनी द्रुमलोचन संगत्री महिषासुरमर्दिनी मधुकैटभ संगत्री रक्तबीज हरामरा जगदीश प्रिया जन्मनाशिनी भवनाशिनी घोरवक्त्रा ललजिह्वा अट्टहासा दिगंबरा भारती स्वर्गदा रामा भोग मोक्ष प्रदायिनी उमा गौरी कराला च कामिनी विश्वमोहिनी। इत्येवं शतनामानि कथितानि वरानेन नामस्मरणमात्रेण जीवन्मुक्तो भवेन्नरः। यः पठेत् प्रातरुत्थाय स्मृत्वा दुर्गापद्वयं मुच्यते जन्मबन्धेभ्यो नात्र कार्याविचारणा। सन्ध्याकाले दिवाभागे निशायां वा निशामुखे पठित्वा शतनामानि मन्त्रसिद्धिं लभेत् ध्रुवम्। अज्ञात्वास्त राजचौदश विद्या भजेदधि तथापि नैव सिद्ध्यै स्यातं सत्यं सत्यं महेश्वरी। इति मुण्डमालातन्त्रे द्वितीये पटले श्रीदुर्गादेव्याः शतनामस्तोत्रं समाप्तम्।